सर्वे लॉगिन कृत्वा क्वचित् अन्यत्र निर्गताः। अच्छा जी, तज्जलान् इत्यस्य हेतुसमर्पकवाक्यान्तरत्वे भी ब्रह्म विशेषणं तद् इति प्रदर्शनाय तज्जलान् इदं सर्वम् इत्येतद् वाक्यतया उपन्यासः। यद्वा भिन्नवाक्यतया एव उपन्यासः। अत्र तज्जलान् इति तज्जलान् इत्यस्य हेतुसमर्पकवाक्यान्तरत्वेपि सर्वविशेषणं तद् इति प्रदर्शनाय तज्जलान् इति तज्जलान् इदं सर्वम् वाक्यतया उपन्यासः। तज्जलान् इति तत् इति अस्मिन् तज्जलान् इत्यस्य पूर्ववर्ती तत् पदम् अत्र अभिप्रेतम्। यद्वा भिन्नवाक्यतया एव उपन्यासः तज्जलानिदं सर्वमिदम् इति प्रथमं हेतुवाक्येन उपन्यासः। प्रतिज्ञावाक्यगतस्य इदं शब्दस्य तत्र प्रयोजनाभावेन अनपेक्षितत्वात् हेतुवाक्ये विशेष्यवाचक पदापेक्षणाच्च यस्य येनार्थसम्बन्धो दूरस्थेन अपि तेन सह। प्रतिज्ञावाक्यगतस्य इदं शब्दस्य प्रतिज्ञावाक्ये सर्वं खलु इदं ब्रह्म अस्मिन् यत् इदं पदम् आगच्छति तस्य इदं पदस्य तत्र प्रयोजनाभावेन अनपेक्षितत्वात्। तत्र सर्वं खलु ब्रह्म इत्येव कथं न उच्यते। सर्वं खलु इदं वाक्यस्य अत्र किं प्रयोजनं? तत्र प्रयोजनाभावः। दृश्यस्य प्रतीतिः इदं पदेनैव भवितुम् अर्हति सर्वं किं इदङ्कारास्पदत्वेन तत्र लिखन्ति मधुसूदनस्वामिचरणाः नन्विदङ्कारास्पदत्वेन अनात्मभ्यः सर्वो जनम् आत्मानं विविच्य जानाति दुःखं चानुभवति। ये अस्मिन् किं वर्तते सिद्धान्तबिन्दु इत्यस्मिन्। तो तत्र इदङ्कारास्पदत्वेन इदम् इति पदम् अत्र यदि सर्वम् इति स्यात् इदम् इति पदस्य को अर्थः? सर्वत्वं वस्तुगत्या अर्थगत्या एव सर्वं नाम सर्वम्। ब्रह्मणः सार्वात्म्यम् इदन्ता अनवच्छिन्नत्वमन्तरेणपि ब्रह्मणः सर्वत्वं सिद्ध्यत्येव। तो तत्र इदम् इति पदस्य अत्र को अर्थः किं? तत्र प्रयोजनाभाव अनपेक्षितत्वात् हेतुवाक्ये विशेष्यवाचकपदापेक्षणाच्च यस्य येनार्थसम्बन्धो दूरस्थेनापि तेन सा। यस्य पंक्ति स्पष्टं न भवति। यस्य येन अर्थसम्बन्धो दूरस्थेनापि तेन सह। आकाङ्क्षावशात् यस्य येन सम्बन्धः भवितुं वै तेनैव भाव्यम् इत्यर्थः। तर्हि सर्वं खल्विदं ब्रह्म इति प्रतिज्ञावाक्यानन्तरं कुतः सर्वं खल्विदं ब्रह्म? तज्जलान् इति तर्हि तस्मात् जायते तस्मिन् लीयते इत्यादि तस्मिन् अनिति इति कृत्वा सर्वत्वमस्ति। तदतिरिक्तसत्ताकत्वाभावात् सर्वमिदमिति वक्तुं शक्यते। भवन्तः एव तत्र प्रमाणम्। अर्थतो हि अर्थतो हि असमर्थानाम् आनन्तर्यम् अकारणम् इति वार्तिकोक्तरीत्या हेतुवाक्ये अन्वयः। अर्थतोः हि असमर्थानाम् अर्थानाम् आनन्तर्यम् अकारणम् इति वार्तिकोक्तरीत्या वाक्ये अन्वयः। एवं च सर्वशब्दस्य अनुषंगो न कार्य इत्यभिप्रेत्य सर्वमिदम् इति अन्वयो दर्शितः। तत्र सर्वशब्दस्य अनुषंगः न कार्य इत्यभिप्रेत्य सर्वम् इदम् इत्यन्वयो दर्शितः। इदं शब्दः प्रतिज्ञावाक्य प्रस्तुत सर्वपरामर्शी ज्ञापनार्थम् प्रतिज्ञावाक्य प्रस्तुत सर्वपरामर्शी ज्ञापनार्थं सर्वम् इति परामर्श ज्ञापनाय इदं पदम् अत्र प्रयुक्तम्। एवम् आचार्य।
ज्ञापनार्थं सर्वपदं न तु तद्व्याख्येयपदम्। ततश्च ब्रह्माधीनजन्मस्थितिध्वंसकम् एतद् इति एतावदेव हेतुवाक्य व्याख्यानं सर्वं चिदचिद्रूपम् इति प्रतिज्ञावाक्यगत सर्वपदव्याख्यानं चिदचिदात्मकं सर्वं वस्तुरूपम् अपृथक् सिद्ध धर्मशरीरं वा अस्य इति यथोक्तम्। अपृथक् सिद्ध धर्मशरीरं वा अस्य अत्र पुनः भवति प्रतिज्ञावाक्ये चिदचिदात्मकं सर्वं वस्तुरूपम् अपृथक् सिद्ध धर्मशरीरं वा अस्य इति तथोक्तं। न च प्रतिज्ञावाक्य गत सर्वशब्दस्य ब्रह्मपर्यन्तत्वे तदर्थपरामर्शिनः इदं शब्दस्यापि तत्पर्यन्तत्व नियमः। तज्जलानित्येतद् अन्वय औचित्येन विशेषणभूतप्रपञ्चमात्रपर्यवसायित्वोपपत्तेः। तो प्रतिज्ञावाक्ये सर्वशब्दः ब्रह्मपर्यन्तत्वम्। तो इदं शब्दस्य ब्रह्मपर्यन्तत्वे का बाधा? तत्र इदमपि तत्र सर्वस्यैव ज्ञापकमस्ति। किं सर्वं सर्वं पदेन सर्वनाम्नः किं सर्वम् इति जिज्ञासया इदं पदेन दृश्यजातं सर्वम् इति अर्थः गृहीतुं शक्यते। तर्हि तस्यापि सर्वपदे तदर्थपरामर्शिनः इदं शब्दस्यापि तत्पर्यन्तत्वनियमः। एवं सर्वपदस्य यदि तत्र पर्यन्तत्वनियमः इदं पदस्यापि तद्ग्राह्यत्वेन तत्र पर्यन्तनियमः भवितुमर्हति। न च प्रतिज्ञावाक्यगत सर्वशब्दस्य ब्रह्मपर्यन्तत्वे तदर्थपरामर्शिनः इदं शब्दस्यापि तत्पर्यन्तत्वनियमः इति अत्र वादिना प्रत्याक्षिप्यते। कथं? न च प्रतिज्ञावाक्यगत सर्वशब्दस्य ब्रह्मपर्यन्तत्वे तदर्थपरामर्शिन इदं शब्दस्यापि तत्पर्यन्तत्वनियमः तज्जलानित्येतद् अन्वयौचित्येन। तो तज्जलान् इति अन्वयौचित्येन विशेषणभूतप्रपञ्चमात्रपर्यवसायित्वोपपत्तेः। एवम् इदं शब्दस्य तज्जलान् इति एतद् अन्वयस्य इति अन्वयात् अन्वयौचित्येन विशेषणभूतप्रपञ्चमात्रपर्यवसायित्वोपपत्ति त्रेधा तण्डुलान् विभजेत इति दार्शिक हविरमात्रोपलक्षकस्य तण्डुलपदस्य अर्थैकदेशानां तण्डुलानां मध्यमानिवाक्यगत सर्वनामभिः परामर्शदर्शनात्। सागर बुद्बुद दृष्टान्तेन प्रपञ्चयोः अचये त्रेधा तण्डुलान् विभजेदित्यत्र दार्शिक हविमात्रोपलक्षकस्य तण्डुलपदस्य अर्थैकदेशानां तण्डुलानां ये तत्र यानि तण्डुलानि तत्र तस्मिन् दार्शिक हवि इत्यस्मिन् हूयमानानाम् एव त्रेधा विभागः अत्र अभिप्रेतौ। ततश्च ब्रह्मादीनम् न च प्रतिज्ञावाक्येन तण्डुलानां मध्यमानि वाक्यगते सर्वनामविपरामर्शदर्शनात् सागर बुद्बुद दृष्टान्तेन ब्रह्मप्रपञ्चयोरप्रतिकसिद्धिमात्रं भाष्ये कण्ठत उक्तम्। ये कण्ठीरवेण ये श्रीधराचार्येण न सत्कृतम्। ये जलबुद्बुदवत् ये को वर्तते शिवमणिजी गतः वेदस्तुत्यां जलबुद्बुदवत् इति तत्र जलबुद्बुदस्य एकान्ततः बुद्बुदानां जलमयत्वं न भवति। वायुसंसर्गेण बुद्बुदाः भवन्ति। एवमेव मायासंसर्गेण स्थानीयानां जीवानाम् उत्पत्तिरो भवति। तो यद्यपि अत्र कण्ठीरवेण उक्तं भाष्यकारेण तथापि तयोरात्मशरीरभावः श्रुत्यन्तरालोचनेन सिद्ध्यति इति कण्ठतो नोदाहरतः। सागरबुद्धदृष्टान्तेन ब्रह्मप्रपञ्चयोः अपृथक् सिद्धेः तोक्तं, किन्तु तयोः सागरबुद्धयोः आत्मशरीरभावः श्रुत्यन्तरान्तेन सिद्ध्यति इति कण्ठतः न उदाहरतम्। अतएव एवं वक्तुं न शक्यते यत् बुद्बुदानि समुद्रशरीराणि न क्वापि एवं विधः उक्तिः प्रसिद्धः। सत्यमाचार्य एवं जलबुद्बुदवत् तस्मात् सर्वमिदं श्रुति
अर्धवर्णनं समञ्जसम् एव। तो एतावता यत् श्रुत्यर्थं प्रोक्तं, श्रुत्यर्थवर्णनं नाम श्रुत्यर्थं वैषां पक्षः जडाजडप्रपञ्चस्य ब्रह्मशरीरत्वम् इति एव सर्वं खलुविदं ब्रह्म इति श्रुत्यर्थः। तत्सर्वं समञ्जसम्। निर्णीतमर्थं प्रकृतसाध्ये हेतुत्वेन संगमयति तस्मादिति। तस्मात् उपास्यत्वेन उपक्रमगतं ब्रह्म एव मनोमयत्वादि धर्मकम्। उपास्यत्वेन न च मनोमयत्वादिकं संसारिणो लक्षणम् उपास्याकार परिग्रह तस्य परिच्छेद संभवात्। एवं उपास्यत्वेनैव मनोमयादि धर्माणां ग्रहणं भवति। उपासनार्थम् उपास्यत्वेनैव वस्तुतः ब्रह्मणि तत् न भवति। अप्राणो ह्यमनाशुपुरा इत्यादिना मनसा तत्र न स्तत्वात् केवलं तरङ्गायमाणं यत्किमपि स्वरूपं तदेव मनस्त्वेन ग्राह्यं पारमार्थिकता नास्ति। मनसे वेदमाप्तव्यं नेह नानास्ति किंचन। तत्र नानात्वनिषेधे उपनिषद्वाक्यं वर्तते मनसे वेदमाप्तव्यं। मनसा नाम गुरु शास्त्र सज्जन संपर्केन संस्कृतेन मनसा इदं माप्तव्यम्। सत्यं नो चेत सर्वेषां हालिकानाम् और आविकानाम् अपि ब्रह्मग्रहणं भविष्यति। मनसा तैः यत्किमपि ऊह्यते तस्य ब्रह्मभावः न भवति। यन्मास्तात् यदि शास्त्रदृष्ट्या ब्रह्म तत्त्वं पर्यालोचयन्ति, शास्त्रदृष्ट्या और गुरुपरम्परातः शास्त्र तात्पर्यं विनिश्चित्य तादृशेन मनसा इदं आप्तव्यं नेह नास्ति किंचन। तदनन्तरं भवति नानात्वनिषेधः। तादृशेनैव मनसा ग्रहीतुं शक्यते सामर्थ्यात् तस्मिन्नेव सामर्थ्यं नात्र अन्यस्मिन्। अत एव तत्र सत्त्वपदेनैव गृह्यते तादृशं चित्तं, न तु मनःपदेन। शुद्धसत्त्वेन ग्राह्यम् इत्यर्थः। अच्छा, अत्र मंत्राणां भगवत्याः चिदगगनचन्द्रिकायाम् एकमं तव भात्यनावृतो द्वादश क्रमचिदूर्मिडम्बरः सृष्टिकार्युदयमेति यन्मुखे यः स्फुटो निरवधिर्निराश्रयः। तो प्रवाहस्य स्वातन्त्र्यं भगवत्याः यद्भवति अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा। यथा वायुः केनापि अप्रतिबद्धः वायुः प्रवहति अहमेव वात इव प्रवाम्य आरभमाणा भुवनानि विश्वा। एवं एकमम्ब तव भाति अनावृतो। अनावृतः स्वभावतः अपि अनावृतः। तस्य अनावृतरूपत्वात् न निरोधोऽस्ति करे। क्वचित् तस्य प्रसरव्याघात हेतोः अभावात् अनावृतः। ये द्वादशक्रमचिदूर्मिडम्बरः। तत्र द्वादशक्रमः सृष्ट्यादिक्रमः एव द्वादशक्रमः। किन्तु अत्र तन्त्रसारे चतुर्थान्ति आनिके द्वादश प्रकाराः अग्रे विचारयिष्यामः। तदनन्तरं सृष्टिकार्युदयमेति यन्मुखे भगवत्याः कालकर्षिण्याः यन्मुखे सृष्टिः कालीरूपेण यदुदयः भवति यः स्फुटो निरवधिर्निराश्रयः स भगवत्या तव द्वादशक्रमचिदूर्मिडम्बर। कीदृश उडम्बरः कीदृशः चिदूर्मि चित् रश्मीनाम् ऊर्मीणां शक्तीनां डम्बरः विलासः समूहः वा तत्कीदृशः यत्र सृष्टिकाल्याः उदयः भवति यस्य मुखे यः स्फुटो निरवधिर्निराश्रयः। यस्य मुखे यस्य कीदृश उदयः स्फुटः निरवधिः और निराश्रयः। एवं विधः यन्मुखे सृष्टिकाले उदय चिदम्बरः विशिंशति। यः पदं यः स्फुटः निरवधि निराश्रयः द्वादशक्रमचिदूर्मिडम्बरः
डम्बरस्य विशेषणम्। एवं पदसंगतिः। हे अम्ब तव प्रकाशात् बहिर्भूततया निरर्गलविजृम्भमाणसमर्थाय अप्रतिहतः निरर्गलः विजृम्भणसमर्थायाः क्रम एव कालः स एव चिद्रूपः तेजसां पिण्डः ततस्वभावादेव ऊर्मयः मरीचिपुञ्जाः प्रतिक्षणं बहिर्निस्सरन्ति। अग्रे अस्मिन् बहवः उदाहृताः क्रमस्तोत्रात् बहवः श्लोकाः उदाहृताः सन्ति। महाविनोदार्पितमात्रचक्रप्रक्रान्तसङ्घट्टगमागमस्थां मरीचिपुञ्जाः प्रतिक्षणं कथं द्वादश ते स्वरसतोपि विरसित स्वरसतोपि भगवत्या केन आयासं विना एव तासां निस्सरणं भवति, तासां प्रथनं भवति। यः डम्बरः समूह आवरणं मण्डलं वा, तत्र डम्बरः मण्डल इति पदं समीचीनं, मरीचीनां मण्डलं समीचीनं प्रतीयते। चिन्मरीचि पुञ्जानां 12 एव प्रकाराः एवकारेण तत्र सृष्ट्यादि प्रपंचम त्रि कृत्वा और कति भवन्ति सृष्टि स्थिति लय तिरोधा अनाख्य भाषा, तो एवं कृत्वा त्रि कृत्वा अन्यथा 15 भवितव्य। तो कस्य सृष्टि कृत्ये तत्र संहारः न भवति, सृष्टि कर्म संहारः न भवति, स्थिति संहारः न भवति, अनाख्य और भाषा न भवन्ति। एवं व्यावृत्य अंतर्भाव बहिर्भावाभ्यां 12 परिमिताः अवशिष्यन्ते। अतएव उक्तं चिन्मरीचिपुञ्जानां 12 एव प्रकाराः संभाविताः। तो तद्रसारस्य उदाहरणं दीयते। संवित पूर्वम अंतरेव भावं कलयति, ततो बहिरपि स्फुटतया कलयति द्वितीयः स्थितिः। तत्रैव रक्तिमतया गृहीत्वा ततस्तमेव भावम् अन्तः उपसञ्जिहीर्षया कलयति इति तृतीया स्थितिः। चतुर्थः ततश्च तदुपसंहर विघ्नभूतां शंकां निर्विणोति च ग्रसति च। चतुर्थ ग्रस्त शंकां भावभागम आत्मनि उपसंहारेण कलयति इति पंचमः। तत् उपसंहृतृत्वं ममेदं रूपम् इत्यादि स्वभावमेव कलयति इति सप्तमः। तथोपसंहृत स्वभाव कलने कस्यचित् भावस्य वासनात्मना अवस्थितिं कस्यचित् संविद मार्गावशेषतां कलयति इति सप्तमः। अष्टमः ततस्वरूप कलनानन्तरीय कत्वेनैव करणचक्रम् इन्द्रियचक्रं कलयति, ततः करणेश्वरमपि कलयति। नवमः। दशमी ततः कल्पितं मायेयं प्रमात्र रूपम् अपि कलयति। संकोच त्यागोन्मुख विकास ग्रहण रसिकम अपि प्रमातारं कलयति। अत्र प्रमात्रे मायीय प्रमाता भवति, तद्वत् चिति संको चित्तं मायीय प्रमाता, तदनन्तरं भवति मायीय प्रमाता। माया अधस्तनीय शून्य प्रमाता अपि अस्य पर्यायः। संकोच त्यागोन्मुख विकास ग्रहण रसिकम अपि प्रमाद। तत्र संकोच त्याग उन्मुख विकास ग्रहणम यदि प्रमातुः भवति, तत् यद्यपि मायीय प्रमातृत्वं तत्र नास्ति, तथापि तथा किंचित बहिर्मुख दशायां शुद्ध विद्याया बहिर्मुख दशायां तत् यत् प्रमातृत्वं तं च कलयति, ततो विकसितम् अपि रूपं कलयति। एवं 12 विकसितम् अपि रूपं कलयति। एभिरेव शक्तीनां भेदद्वादकैः समस्तव्यस्तरूपेण सकलोऽपि लोकव्यवहारो नितरां समभिप्रचाल्यते। एकैव संविदरूपा काली स्वस्वातन्त्र्यमहिमना मानमेय मात्र रूप त्रिपुट्यां स्वस्वातन्त्र्यमहिमना। ये संविद रूपा कालिका एव भगवतः स्वातंत्र्य शक्ति ईश्वरस्य भवति, ईश्वराश्रिता स्वातंत्र्य शक्ति। स्वातंत्र्य महिमना मानमेय मात्र रूप त्रिपुट्यां 12 भासते आत्मानं 12 कलयति। यत् पुराणोक्तं 12 आडंबर 12 चक्रे चिदूर्मिडंबर।
द्वादशचक्रिचतुर्विडम्बराकृतिः स्वात्मानम् अतस्तस्याः संज्ञा भिन्नभिन्ननामभिर्भिद्यते। तत्र कथयति माहेश्वराभिनवगुप्तः माहेश्वरी एव तत्र माहेश्वरी ब्राह्मी कौमारी इन्द्री इत्येव विधानानि सन्तु इति अस्माकम् आग्रहः नास्ति। स्वक्रमानुसारेण स्वदेश काल इत्यादि अनुरोधेन तेषां यत्किमपि नाम दद्यात् तत् किन्तु सिद्धान्ततस्तु मानमेय मातृरूपत्रिपुट्यां द्वादशधा भेदमापन्ना सा एव भगवती कालकर्षिणी विद्यते। शोभनं जी बॉबी भट्ट जी जी सांग हाँ बहुक्लिष्टं वर्तते। जी सांग मंत्राणाम् उदयहेतुरसो व्योमरूपा व्योमनी स्थितापि तदवर्जिता सर्वरूपापि सर्वरहिता विश्वात्मिकापि विश्वोत्तीर्णा। ग्रन्थः क्व गतः? ग्रन्थः नास्ति। जी एसटी कॉमिशन विश्वोत्तीर्णा सृष्टिकाली सर्वादौ सृष्टिकाली तस्याः लक्षणं श्रीपञ्चशतिका स्तोत्रे पंचशतिकातो अत्र दीयते। मंत्रोदया व्योमरूपा व्योमस्था व्योमवर्जिता सर्वा सर्वविनिर्मुक्ता विश्वस्मिन् सृष्टिनाशिनी। देवो मंत्रोदया मंत्राणाम् उदयः यत्र भवति व्योमरूपा तत्र आकाशरूपा व्योमस्था व्योमे स्थिताः व्योमवर्जिता व्योमातिका। अस्य दिव्याः अस्माकं गुरुक्रमेऽपि आसाम् अर्चना क्रियते। व्योमरूपा व्योमस्था व्योम व्योमगाम्बा व्योमातीता व्योमगा एवं पंचविधाः आकाश तत्र चिदाकाश अवच्छिन्नायाः चिदाकाशे वर्तमानायाः भगवत्याः अत्र गुरुक्रमेण अर्चना क्रियते। गुरुक्रमे अर्चना क्रियते। सर्वा सर्वविनिर्मुक्ता विश्वस्मिन् सृष्टिनाशिनी। सृष्टि संहार हेतु सृष्टि स्थिति सृष्टि संहार भवति सृष्टिनाशिनी। या कला विश्वविभवा सृष्ट्यर्थ करणक्षमाः विश्वविभवा विश्वाकारेण या कलाः प्रसरन्ति सृष्ट्यर्थ करणक्षमाः। सृष्ट्यर्थकरणक्षमा सृष्टि स्थिति सृष्टि संहार इत्यादि कृत्येषु समर्थाः। यदन्तः शान्तिमायाति तदनन्तरं शान्तिमायाति शान्ता कला सा एव भवति सृष्टिकाली। तत्र पंचशतिका स्तोत्रे एवं सृष्टिकाल्याः लक्षणं। क्रमस्तोत्रे तु कौलार्णवानन्दघनोर्मिरूपामुन्मेषमीशोभयमाजयन्तः निलीयते नीलकुलालये या कुलालये वा अत्र पाठभेदः वर्तते। निलीयते नीलकुलालये या तां सृष्टिकालीं सततं नमः। निलीयते नीलकुलालये वा अत्र विकल्पस्य तु कस्य प्रसङ्गः नास्ति। कथं जी गर्गः वा सर या स्यात् वाक्यमर्थं वा यत्पदस्य तत्र सापेक्षत्वात् सा इत्यत्र अग्रे उच्यते एव। काली इति भगवता भगवत्या नाम्नो निर्वचनं विभिन्नतन्त्रेषु दृश्यते। तत्र महानिर्वाणतन्त्रे सृष्टि काली इति अस्य निरूपणं भवति। कालसङ्कलनात् काली सर्वेषाम् आदिरूपिणी कालत्वादादिभूतत्वाद् आद्या काली इति गीयते। कालस्य सङ्कलनं क्रियते सर्वेषाम् आदौ भवति एका कालत्वात् कालरूपिण्याः भूतादीनां ग्रासात् भूतत्वात् कालत्वाद् आदिभूतत्वात् सर्वादौ आद्या तर्हि एव भगवत्या आद्या इति नाम वर्तते। आद्या काली इति गीयते। अन्यत्र काली इति का इत्यस्य अग्रे किं दीयते? खण्डावग्रह दत्ते सति का अली काली साचल कन्यका विजयते मातंग कन्यामयी। तत्र का अली इति यथा सहेलादयः अन्योन्यं सम्बोधयन्ति अली इति पदेन का अली इति वीप्सायां काली साचल कन्यका विजयते मातंग कन्यामयी। क्यों जी वो बड़ी जी सांग कावधेनुतन्त्रे कालसङ्कलनात् काली कालग्रासं करोत्यतः कालम् अतिग्रसयति कालम् अपि ग्रसति
कालस्य ग्रासं कालं महाकालमलं ग्रसन्ति नक्तं महाभूतलये लये श्मशाने दिक्खेजरी चक्रगणेन साकं तत्र कालस्यापि ग्रसनात् महाकालस्यापि ग्रसनात् कालाग्निरुद्रः लयमेति यस्यां कालाग्निरुद्रस्य सम्पूर्णस्य चिदचिदप्रपञस्य नाशहेतुत्वात् संहारकारित्वे सति अपि स एव संहृत्य जडाजडप्रपञ्चं संहृत्य स्वयं भगवत्यां स तु लयं प्राप्नोति। कालाग्नि को बहुतात्र मृगेन्द्र तंत्रम अधीतम न वा न अधीतम नहीं स्वामी। तत्र यस्योः विस्तरः वर्तते कलनात् सर्वभूतानां महाकाल उदित महाकालः वे नामद्वयश्च नवर्थसंज्ञायां कारणम् अपि निर्दिष्टम् तव रूपं महाकाली जगत्संहारकारकः महासंहारसमये कालः सर्वं ग्रसिष्यति कलनात् सर्वभूतानां महाकालः प्रकीर्तितः महाकालस्य कलनात् त्वमाद्या कालिका एवं पंचाशतिका ग्रंथे और अस्मिन् कामधेनुतन्त्रे द्वितीयं किमासीत् क्रमस्तोत्रे काली इति पदस्य इत्यस्य पदस्य अर्थं तात्पर्यं प्रतिपाद्य इदानीं ज्ञानतत्त्वप्रदत्वम् अपि समुपदिष्टम् कालनियन्त्रणात् काली ज्ञानतत्त्वप्रदायिनी कालस्य नियमनं भवति कालस्य नियमनं तत्र ये सा एव अहमेव तत्र किं भवति अहं राष्ट्रीयसङ्गमनि वसूनां शिशिः प्रथमाजिज्ञानम् अहं रुद्रे विश्वरामि अहं रुद्रैरादित्यैरुत विश्वदेवये तो भगवती एव गृहान् द्वादश राशिषु तत्र स्थानेषु कस्मिन् कः ग्रहः केन ग्रहेण सह स्थापनीयम् और ततः अग्रे अस्मिन् राशि अस्मिन् भावे वा कः ग्रहः ततः क्व नेतव्यं तत्सर्वं भगवत्या एव क्रियते कालनियन्त्रणात् काले कालं नियन्त्रयति त्रुटि फलं निवेशम् आरभ्य प्रलयपर्यन्तं कालं व्याप्य तिष्ठति तस्य नियमनं करोति तत्र स्वच्छन्दादिमते समनीयवस्थायां स्थितम् अणुं ततः आकृष्य और कालातीते उन्मनीयवस्थायां स्थापयति अतएव तस्याः नाम कालकर्षिणी कालमहाकालपदवाच्यस्य शिवस्यापि नियन्त्रिका काली एव एवमेव विद्याकामः शिवं भजेत् ये को वर्तते विद्याकामः शिवं यजेत् श्रीमद्भागवते ब्रह्मवर्चस्विता कामः यजेत ब्रह्मणस्पतिं कश्चित् भागवतं केनचित् कश्चित् भागवतं जानाति यत् विद्याकामः दाम्पत्यकामी किं उमां यजेत् कथा विघ्न विघाताय यजेत गणनायकं तत्रैव वर्तते विद्याकामः शिवं यजेत् अकामः सर्वकामो वा सर्वकामोदारधि तीव्रेण भक्तियोगेन यजेत पुरुषोत्तमम् इति वचनमपि शक्तिमतोरवेदोपचारादेव वस्तुगत्या विचारे क्रियमाणे ज्ञानतत्त्वस्य अधिष्ठात्री काली तस्मात् तददातृत्वं तस्या एव अतएव स्त्रीमुखात् उत्थरेत् प्राज्ञः स्त्रीमुखे एव निक्षेपेत् ये संप्रदायविदाम् आघोषः सार्थकत्वं विभवति मुखं निस्सरणम् इति अमरकोश स्त्रीमुखादुद्धरे यत्र स्त्रीमुखात् उत्थरेत् प्राज्ञः स्त्रीमुखे एव निक्षेपेत् ये अत्र ये काचित् आगमिकी प्रक्रिया अपि वर्तते तन्त्रसारे अस्य संकेतः वर्तते किन्तु अस्मात् मते तु मुखात् यद् आगच्छति मुखे निक्षेपेत् गृह्यादेर् मुखभूतस्य मुखं नाम उपलब्धिस्थानम् द्वारप्रदेशस्य निस्सरणम् इति संज्ञा यस्य चिन्मरीचिनिबहस्य मुखे द्वारे प्रदेशे सृष्टिक्रमशुभारम्भकर्त्री सृष्टिकाली उदयं क्रमं प्राप्नोति मूलरूपाद् बहिः निस्सरणम् एव करणं सृष्टिरप्य अक्षुब्धप्रान्तगम्भीरान् मूलाद् बहिर्निसरणरूपं कर्म इव
तस्यारंभिका सृष्टिकार्येव यो हि द्वादशधा प्रोच्छलन् क्रमचित् रूप ऊर्मीणां डम्बरश्चिदश्मिर् प्रवाहो विचार्यमाणो निस्सीमः स्वतन्त्रश्चेति सुस्पष्टं सचचिदरश्मि प्रवाहो अनावृतः सन् भाति प्राधान्येन इति जगतः प्रकाश विमर्शतया इत्येव फलितम्। सृष्टि इत्यत्र राहुशिरवत् सृष्टि अभेदेयी है। सृष्टिरेव यतो हि सृष्टिः स्वयं स्वात्मानम् अपुरतत् इत्यादिवत् भगवती आद्या स्वयं सृष्टिरूपेण स्वात्मानं सृजति। अतएव सृष्टि काली इति पदे राहुशिरवत् औपचारिकी सृष्टि वर्तते। एतेन सृष्टेर्नित्यत्वकल्पनापि तं युज्यते। यदा वर्तते मीमांसकानां मते न कदाचित् अनीदृशं जगत्। सत्यमाचार्य एवं तो एतेषां क्रमे सृष्टेः नित्यत्वकल्पनापि संयुज्यते। यथोक्तं प्रतिभिज्ञा हृदये प्रथमसूत्रे चितिस्वतन्त्रा विश्वसिद्धिः हेतुः इति विश्वस्य सिद्धौ निष्पत्तो हेतुत्वं स्वतन्त्रायाः चितेरेव कार्यस्य जगतोऽपि चिद्रूपत्वम् अनायासेन सिद्धम्। जगतः अपि चिद्रूपत्वं तत्र कार्यसंविद एव स्वयं स्वात्मानं जगदाद्याकारेण स्फुरति। हन्तानन्तस्फुरत्ता जयति जगति सा शाङ्करी स्पन्दशक्ति सा जगदाकारेण संपूर्णं जगद्रूपेण सा स्फुरत्ता एव तत्र वर्तमाना। अतएव भगवत्याः शरीरम् अपि सृष्टिरूपत्वम् अपि भगवत्या एव और सृष्टि प्रक्रिया भी भगवत्या एव। अतएव सृष्टिकाली इति अस्मिन् पदे षष्ठी विभक्तिः औपचारिकी यद्वा अभेदे भवति। परा अपरा परापरा कालदर्शिनी इति चतुस्राणां शक्तीनां सृष्टिसंहारैकगुणितया द्वादशत्वं संपत्स्यते। सृष्टिपरा स्थितिपरा संहारपरा और सृष्टि अपरा सृष्टि स्थिति अपरा संहार अपरा सृष्टिपरा सृष्टि परापरा स्थिति परापरा संहार परापरा एवं द्वादशत्वं संपत्स्यते। तच्च द्वादशत्वं परिणामक्रमस्य काष्ठान्तावतिः। तर्हि उपरि द्वादश इति पदेन द्वादशाडम्बरः इत्यस्य अर्थान्तरोः वर्तते। सूर्यस्य द्वादशभेदवत् चिद्विकाररूपस्य संसारस्यापि द्वादशविधता एव कल्पयितुं शक्यते। तत्र सूर्यस्य द्वादशभेदवत् अत्र बहिरङ्गस्य सूर्यस्य द्वादशभेदवत् यो यस्त्वक्चक्षुश्रवणनसना घ्राणवाण्यङ्घ्रिपाणि पायोपस्स सितिरकमनो बुद्ध्यहङ्कार मूर्तिः तिष्ठत्यन्तर्बहिरपि च जगद्भासयन् द्वादशात्मा मार्तण्डन्तं सकलकरणाधारमेकं प्रपद्ये। तो एकस्यैव अभ्यन्तरे दश इन्द्रियाणि मनोबुद्धिरूपेण भगवान् सूर्यः विराजमानः। बहिश्च नक्षत्रादि आकारेण द्वादशात्मा द्वादश तत्तत् मेघादि राशिषु वर्तमानः भगवान् सूर्यः द्वादशाकृतिः। एवं बहिरपि अभ्यन्तरेपि द्वादशभेदवत् चिद्विकाररूपस्य संसारस्यापि द्वादशविधता कल्पयितुं शक्यते। इत्यर्थः अर्थः अनेन ऊहितः। तदधिकत्वे तन्यूनत्वे वा प्रतिवादी विप्रतिपत्ति संभवात्। अधिके सति केचन तत्र प्रत्यवस्थास्यन्ति यत्र एवं न भवति। न्यूनत्वे सति अपि कस्यचित् विप्लवः भविष्यति। अतएव अध्यात्मशास्त्रेषु आगमशास्त्रेषु यत्र द्वादशविधः प्रपञ्च द्वादशविधः यत्र संसारः वर्णितं तस्य भगवत्याः स्वातन्त्र्येण भगवत्या विलसितं तत् भवति इति ज्ञातव्यम्। निरवधिनिराश्रया विशेषणद्वयेन चिद्वद् जगतोऽपि अनादि अनन्तत्वकल्पना निराबाधा संसूच्यते। और यदि अन्वय एवमपि अन्वयः समीचीनो इदं चिदडम्बरः अस्यैव अडम्बरः यत् चिदूर्मिडम्बरः स एव निरवधिः स एव स्फुटः अत्यन्तस्फुटः। स्फुटत्वं किं? मध्याह्नमार्तण्डस्य मध्याह्नमार्तण्ड स्फीतालोक मध्यवर्ती घटवत् अत्यन्तस्फुटत्वम्। निरवधिः निराश्रयः। निरवधिः निराश्रयः
द्वादशक्रमचिदुर्मिडम्बरः निरवधिर्भवति और निराश्रयः भवति सर्वेषाम् आश्रयत्वात् तस्य अन्यः आश्रयः तस्य न सम्भाव्यते। साम्प्रतं चिदरश्मिसमूहस्य जगतो द्वैविध्यः संस्थापनाय प्रक्रमते। पठ्यते भविजी तस्य देवि हरसंभृतेर्वशात् तस्य देवी हर संप्रतेर्वशात् दुर्निरीक्षतनुरुच्छ्रिताश्रयः सर्वक्षिताश्रयः स्वस्वभावविहितक्रमाक्रमे स्वभावविहितक्रमाक्रमे द्वैध एष तव चित्तिषां चयः। वैध एष तव चित्तिशान्तयः। एतावता निराबाधः और निराश्रयत्वे अद्वैत एव तावत् समर्पितम्। तस्यैव चिदरश्मिसमूहस्य जगतो द्वैधस्य जगतः कीदृशः अर्थरूपः सृष्टिरूपश्च। तो एवं द्वैविध्यं स्थापनाय तस्य देवी तस्य चिदूर्मिडम्बरस्य हरसंभृतेरवशात् दुर्निरीक्ष्यतनुरुच्छ्रिताश्रयः दुर्निरीक्ष्यः द्रष्टुं दुष्करः भवति दुर्निरीक्षः कथम्। और द्वितीयः दुर्निरीक्षः गुरुशास्त्र गुरु तत्र पाशच्छेदन मलापसरण गुरोरनुग्रह विना अत्यंत स्फुटः सन्नपि दृष्टुम् अशक्यत्वात् दुर्निरीक्षतनुः उच्छ्रिताश्रयः यस्वस्वभावविहितक्रमाक्रमे स्वस्वभावेन यस्य क्रमः अक्रमः यस्विहितं यस्य तादृशः तव चित्तिषां चिदग्नि चित् शक्ति रश्मीनां चित् शक्ति प्रभापुञ्जस्य प्रचयः द्विप्रकारः भवति। तत्र द्वैध एष द्विधा तव रश्मी चिदरश्मीनां चित् समूहस्य प्रचयः द्विप्रकारः भवति इति चिदानन्दस्वरूपस्य यामली भावस्य प्रगल्भनं तन्त्रागमदर्शनरहस्य। श्वः अस्य विचारः भविष्यति। ओम नमो अहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावहत्। नारायण भगवान् अद्य रामसलाहि जी न दृष्टः क्वचित् अनुष्ठाने व्यापृतः प्रतीयते।